गुणैः सह सर्वदा वर्तमानोऽपि न सर्वभूयोऽपि जायते पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन च परे अन्ये चैवमजानन्तो श्रुत्वा नेभ्य उपासते तेऽपि चापि तरन्त्येव मृतं श्रुतिपरायणाः संजायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स विनश्यन्तं यः पश्यति स पश्यति पश्यन्ति सर्वत्र समवस्थितमीश्वरं न हि नश्यामनात्मानं ततो याति परां गतिं प्रकृतयैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानं एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म